मल्लारी स्तोत्रम् श्रीशंकरावतारोऽयं खंडराजो महामती तस्मै महालशेषाय मणिमल्लारये नमः। ऋषीणां यस्तपःसिद्ध्या अवतीर्य महीतले दैत्याननाशयत्तस्मै मणिमल्लारये नमः। यो वेदमयमास्थाय महाश्वमपराजितं जङ्घे दैत्यरिपुं तस्मै मणिमल्लारये नमः। पीतवस्त्रपरिधान पीताभरणभूषितः त्रैलोक्यवन्दितस्तस्मै मणिमल्लारये नमः। मार्गशीर्षे महामासे प्रत्यक्तं यन्महोत्सवः योऽभीष्टदो विभुस्तस्मै मणिमल्लारये नमः। देवः प्रतापमार्तण्ड भैरवः शत्रुपृन्तनः सर्वापत्तिहरस्तस्मै मणिमल्लारये नमः। खण्डराज प्रसीद त्वं सर्वापत्तिमपाकुरु पाहि मां त्वं प्रभो तुभ्यं मणिमल्लारये नमः। कायेन मनसा वाचा ये पराधा मया कृताः तां क्षमस्व प्रभो तुभ्यं मणिमल्लारये नमः। खण्डराजस्तुतिमिमां श्रीसन्ध्यं यः पठेद्विजः सर्वान् कामांस्त्वेह शिवलोके महीयते।